प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याम् आतंकवादिभ्यः वित्तपोषणं विरमयितुं नो मनी फॉर टेरर विषयाख्यं तृतीयं मन्त्रिस्तरीय सम्मेलनं सम्बोधयिष्यति। सम्मेलने 70+ देशेभ्यः प्रतिनिधयः तथा अन्ताराष्ट्रिय संस्थाः सम्मिलिताः भविष्यन्ति। गुजरात विधानसभा निर्वाचनाय नामांकन प्रक्रिया संपन्ना जाता। मतदातृभ्यः सर्वाणि दलानि महत् प्रयतन्ते। भाजपाध्यक्षः जेपी नड्डा अद्य प्रदेशे निर्वाचनप्रचारं विधास्यति। तत्रैव कांग्रेस आम आदमी पार्टी इति दलयोरपि मुख्यप्रचारकाः निर्वाचनप्रचारे सन्नद्धाः। भारतीय अंतरिक्षानुसंधान संस्थानाय अद्य ऐतिहासिको दिवसः। हैदराबादस्य स्काई रूट एयरोस्पेस समवायेन निर्मितस्य देशस्य प्रथम निजीक्षेपणस्य विक्रम एस इत्यस्य अद्य प्रातः 11:30 वादने श्रीहरिकोटातः प्रक्षेपणं भविष्यति। संयुक्त राष्ट्रे भारतस्य स्थायी प्रतिनिधिः रुचिरा कम्बोजः संयुक्त राष्ट्र सुरक्षा परिषदि समान प्रतिनिधित्व विषये संबोधितवती। कथितवती यत् सुरक्षा परिषदि परिष्कारकार्याणि न प्रवर्तन्ते। क्रीडा वार्तासु भारतीय क्रिकेट दलस्य न्यूजीलैंड दल विरुद्धं त्रिद्वन्द्वात्मिकायाः 20-20 स्पर्धा श्रृंखलायाः प्रथमो द्वन्द्वः वेलिंगटन इति राजधान्यां क्रीडिष्यते। कुलदीप यादवाय युजवेन्द्र चहलाय च अवसरः सम्भाव्यते। अभिवादये, अहमस्मि प्रज्ञा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विशदीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य नवदिल्ल्याम् आतंकवादीनां कृते वित्तपोषणं विरमयितुं तृतीयं नो मनी फॉर टेरर इत्याख्यं मन्त्रिस्तरीयं सम्मेलनं सम्बोधयिष्यति। अस्मिन् त्रिदिवसीये सम्मेलने आतंकवादीनां कृते वित्तसाहाय्यं विरमयितुं चर्चिष्यते। अस्मात् सम्मेलनात् आतंकवादिभ्यः धनस्रोतांसि निवारयितुं वैश्विक सहयोगे वृद्धिर्भविष्यति। सम्मेलने 70+ देशेभ्यः प्रायः 450 संख्याकाः प्रतिनिधयः सम्मिलिताः भविष्यन्ति। सम्मेलनावधौ 4 सत्रेषु चर्चा विधास्यते। आतंकवादं वित्तसाहाय्य विषयञ्च आलक्ष्य प्रथमसत्रस्य आध्यक्ष्यं केन्द्रीय गृहमन्त्री अमित शाहः निर्वक्ष्यति। रक्षामंत्री राजनाथ सिंहः अद्य कर्णाटक यात्रायाम्। रक्षामंत्री उडुपीनगरे मणिपाल अकेडमी ऑफ हायर एजुकेशन इति उच्च शिक्षा संस्थायाः दीक्षांत समारोहे भागं ग्रहीष्यति। दीक्षांत समारोहे नैकेभिः विशिष्टातिथिभिः सह सहस्रशः छात्राः उपस्थिताः भविष्यन्ति। रक्षामंत्री राजनाथ सिंहः समारोहे मुख्यातिथिरूपेण गमिष्यति। तत्र रक्षामंत्री छात्रैः सह संवादोऽपि विधास्यति। मणिपाल स्थिता उच्च शिक्षा संस्था भारतस्य प्रमुख शैक्षिक प्रतिष्ठानेषु अनुसंधान केन्द्रेषु च अन्यतमा अस्ति। गुजरात प्रदेशे विधानसभा निर्वाचनस्य घोषणा विहिता। द्विचरणात्मकाय निर्वाचनाय अस्मै सर्वाणि राजनैतिकदलानि पूर्णशक्त्या निर्वाचनप्रचारे प्रयतन्ते। सत्ताधीनस्य भारतीय जनता पार्टी इति दलस्य राष्ट्रियाध्यक्षः जेपी नड्डा अद्य प्रदेशे निर्वाचनजनसभाः विधास्यति। सः नवसारी, अंकलेश्वर, पूर्वी राजकोटेषु 3 स्थलेषु जनसभाः सम्बोधयिष्यति। तत्रैव मध्यप्रदेशस्य मुख्यमंत्री वरिष्ठ भाजपा नेता शिवराज सिंह चौहानः प्रदेशे जनसभाः करिष्यति। सः मुन्द्रा, अब्दासा, मोरबी, भावनगरेषु च 4 स्थलेषु जनसभाः सम्बोधयिष्यति। तत्रैव गुजरात प्रदेशे विपक्षदलान्यपि पूर्णबलेन नैर्वाचनरणे सिद्धाः सन्ति। कांग्रेस दलस्य आम आदमी पार्टी इति दलस्य मुख्यप्रचारकाः प्रततं प्रदेशे मतदातॄन् आकृष्टुं प्रयासरताः सन्ति। सर्वाणि राजनीतिकदलानि प्रदेशे स्वीय जयोक्तिं ख्यापयन्ति।
भारतीयान्तरिक्षानुसन्धानसंस्थानाय अद्य ऐतिहासिको दिवसः। भारतीयान्तरिक्षानुसन्धानसंस्थानम् अद्य प्रथमवारम् एकं निजीक्षेपणं प्रक्षेपयिष्यति। अद्य प्रातः 11:30 आन्ध्रप्रदेशस्य श्रीहरिकोटातः अस्य प्रक्षेपणं भविष्यति। विक्रम-S-1 स्थानकः क्षेपणोऽस्ति यत् उपकक्षीय प्रक्षेपणयानमस्ति। क्षेपणयानमिदं स्वीयेन साकं पेलोड इति विस्फोटकशक्त्याः त्रिस्तरैः सह श्रीहरिकोटातः प्रक्षेपयिष्यति। अनेन सहैव हैदराबादस्थितः स्काई रूट एयरोस्पेसः अन्तरिक्षे क्षेपण-प्रक्षेपणकर्तृषु प्रथमः निजी अन्तरिक्षसमवायो भविष्यति। 20-उत्तर-20-सहस्रतमे वर्षे अन्तरिक्षक्षेत्रं वर्धितुम् अस्मिन् निजीक्षेत्राणामपि प्रवेशो अनुमतः। पश्चिमबङ्गप्रदेशे अग्रिमवर्षे पञ्चायतनिर्वाचनात् प्राक् अन्ततः नवराज्यपालस्य नियुक्तिरभवत्। राष्ट्रपतिः द्रौपदी मुर्मुः ह्यः डॉक्टर CV आनन्द बोसं बङ्गालस्य नवराज्यपालत्वेन नियुक्तवती। जुलाईमासे जगदीप धनखडस्य उपराष्ट्रपतिपदाय नियोजनानन्तरं मणिपुरस्य राज्यपालः L गणेशन बङ्गालस्य अतिरिक्तदायित्वं निर्वहति स्म। LPG इति वातीन्धन अनिलकोषाय शीघ्रमेव QR कोड इति सुविधा लप्स्यते, येन अस्य प्रबन्धने सौकर्यं भविष्यति। केन्द्रीयमन्त्रिणा हरदीप सिंह पुरी इत्यमुना उक्तं यत् वर्तमानस्थित अनिलकोषेषु QR कोड इति संश्लिष्यते। तेनोक्तं यत् QR कोड इत्यनया व्यवस्थया अनिलकोषाणां चौर्यवृत्तौ निग्रह, अन्यासां समस्यानां समाधाने सहायता सुप्रबन्धनं च भविष्यति। व्यवस्थैषा पूर्वदिल्ल्यां प्रायोगिकरूपेण आरप्स्यते। राष्ट्रीय रक्षा अकादम्याः तथा भारतीय नौसेना अकादम्याश्च अन्तिमपरीक्षापरिणामाः उद्घोषिताः। अस्याः लिखितपरीक्षा अस्मिन् वर्षे अप्रैल मासस्य 10 दिनाङ्के संघलोकसेवायोगेन विहितासीत्। साक्षात्कारः सेवाचयनमण्डलेन विहितः। संघलोकसेवायोगस्य विज्ञप्त्यनुसारम् ऊनविंशोत्तरपञ्चशताः अभ्यर्थयः चिताः सन्ति। परीक्षायाः परिणामाः संघलोकसेवा आयोगस्य www.upsc.gov.in इत्यस्मिन् वेब फलके उपलब्धाः भविष्यन्ति। पुणे नगरे अद्यारभ्य इण्डो-जापान व्यापार परिषदः 3-दिवसीयः कोनिचिवा पुणे उत्सवः आयोज्यते। एषः उत्सवः भारत-जापान-देशयोर्मध्ये व्यापार संस्कृति शिक्षा सम्बन्धानाम् आदानप्रदानं वर्धयिष्यति। कार्यक्रमे भारत-जापानयोः शैक्षिक संस्थानानां सांस्कृतिक संघटनानां सहभागिता भविष्यति। सममेव भारत-जापानयोर्मध्ये व्यापार सम्बन्धे विश्वाय दृढापूर्ति श्रृङ्खलां निर्मातुं भारत-जापान सहयोगेन नवाचारेण सह च निवेशविषये अपि चर्चिष्यते। संयुक्तराष्ट्रे भारतस्य स्थायी प्रतिनिधिः रुचिरा कम्बोजः संयुक्तराष्ट्रसुरक्षापरिषदि परिष्कारकार्येषु बलप्रदानेन सह सम्भाषितवती। रुचिरा कम्बोजः अकथयत् सुरक्षापरिषदि समानप्रतिनिधित्वस्य प्रकरणं नूतनं नास्ति, परं दुःखावहं यत् प्रकरणमिदमालक्ष्य 4 दशकानन्तरमपि न कोऽपि पदक्षेपः उत्थापितः। रुचिरा कम्बोजः कथितवती यत् सुरक्षापरिषदि स्वीय घोषणापत्रानुसारं कार्याणि कर्तुम् उपयुक्तः समयः वर्तते। It is also important to bear in mind that during this year's high-level week, including the General Assembly debate of the 77th General Assembly, more than 70 heads of government and state and high-level government representatives underlined that reforming the Security Council should be one of our priorities during this session. This broad support for this topic confirms its relevance and urgency. The longer, in fact, the Security Council reform is stalled, the greater its deficit in representation. And representation is an inescapable precondition for its legitimacy and effectiveness. फिलिस्तीन देशस्य गाजापट्टी इत्यस्मिन् क्षेत्रे रात्रौ भवने वह्निदहनेन 21 जनाः कालकवलिताः जाताः। दुर्घटनायां नैके जनाः व्रणिताश्च। उत्तरी गाजापट्टी क्षेत्रे जनसंख्या बहुलस्थाने जाबालिया इत्यस्मिन् शरणार्थी शिविरे एकस्मिन्
चतुर्तलीयस्य निवासभवनस्य शीर्षे तले भीषणवह्निदहन दुर्घटना जाता। घटनानन्तरं व्रणिताः जनाः चिकित्सालयं प्रापिताः। फिलिस्तीनदेशस्य राष्ट्रपतिः महमूद अब्बासः इमां घटनां राष्ट्रियत्रासदी इति उक्तवान्। एकदिवसीयः शोकः च घोषितः। तत्रैव इस्रायेलदेशेन कथितं यत् आवश्यकतायां सति चिकित्सोपचाराय अनुमतिं ते प्रदास्यति। क्रीडा वार्तायां 20-प्रतिविंशति श्रृङ्खलास्पर्धायां भारतीयं दलं न्यूजीलैण्ड दलविरुद्धं क्रीडिष्यति। त्रिस्पर्धात्मिकायाः श्रृङ्खलायाः प्रथमो द्वन्द्वः शुक्रवासरे अद्य न्यूजीलैण्डदेशस्य राजधान्यां वेलिङ्ग्टन् नगरे क्रीडिष्यति। दलनायकत्वेन हार्दिकः पाण्ड्या, केन् विलियम्सन् भविष्यतः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।